श्रीमद् वाल्मीकि रामायणं सुंदरकांडं एकोन पंचाशः सर्गः ततस्स कर्मणा तस्य विस्मितो भीम विक्रमः हनुमान् क्रोधताम राक्षो रक्षोदिपवमैक्षत व्राजमानं महार्येना काञ्चनेन विराजत मुक्ता जाल वृतेनात मुकुटेन महाद्युतिम् वज्र संयोग संयुक्तैर् महार्हमणि विग्रहैः हेमैराभरणैश्चित्रैः मनसेव कल्पितैः महार्हक्षौमसंसीम्वीत रक्तचन्दनरूपित रूषितं स्वनुलिप्तं विचित्राभिर्विविधाभिश्च भक्तिभिः विचित्रं दर्शनीयैश रक्ताक्षौर् भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रं प्रलब्धं दशनच्छदैः शिरोभिर्दशभिर्वीरौ व्राजमानं महौजसं नानाव्यालसमाकीर्णैः शिखरैरिव मन्दरं नीलाञ्जनच्छयप्रख्यं हरेणोरसि राजता पूर्णचन्द्राभवक्रेण सबालार्कमिवाम्बुदं बाहुभिर्बद्धकेयूरैः चन्दनोत्तमरूषितैः व्राजमानाङ्गदैर्भीमैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगचित्रिते उत्तमास्तरणास्तीर्णे सुपविष्टं वरासने अलङ्कृताभिरस् अलङ्कृताभिरत्यर्थं प्रमादाभिः समन्ततः बालव्यजन हस्ताभिरात्मसमुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैर्निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिश्चतुर्भिर्बलदर्पितं परवृष्टितं लोकं चतुर्भिरिव सागरैः मन्त्रतत्त्वज्ञैः अन्यैश्च शुभदर्शिभिः आश्वस्यमानं सचिवैः सुरैरिव सुरेश्वरम् अपश्यद् राक्षसपतिं हनुमानति तेजसं ओष्ठितं मेरुशिखरे सतोयमिव तोयदम् सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोदिपसमवैक्षत राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यम् अहो सत्त्वमहो द्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तया युक्तता यद्धर्मो न बलवान् स्यादयं राक्षसेश्वरः स्यादयं सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर् नृशंसैश्च कर्मभिर्लोककुत्सितैः सर्वे बिभ्यति कल्वस्माल् लोका सामरदानवाः अयं ह्यः सहदे कृतः कर्तुमे कार्णवं जगत् इति चिन्तां बहुविधाम् अकरोन्मति मान्कपिः दृष्ट्वा राक्षसराजस्य प्रभावमितौजसः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे एकोनपञ्चाशः सर्गः।